भगसत्यराधो भगेमां धियमुदवदन्नः भगप्रणो जनय गोभिरश्वैर्भगप्रणृभिर्नृवन्तस्यामा उतेदानीं भगवन्तस्यामोत प्रपित्व उत मध्ये अह्नाम् उतोदितामघवन्थोर्यस्य वयं देवानागुं सुमतौ स्यामा। भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तस्यामा। तन्त्वा भग सर्वयुज्जोहवीमिषनो भगपुर एता भवेह समध्वरायोषसो नमन्तदधिक्रावेव शुचये पदाय अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो।